पादारविन्दार्चनैः कञ्चित् ध्यानसमाधिभिश्च नतिभिः कञ्चित् कथाकर्णनैः कञ्चित् कञ्चिदवेक्षणैश्च नुतिभिः कञ्चित् दशामीदृशीं यः प्राप्नोति मुदा त्वदर्पितमना जीवन् समुक्तः खलु बाणर्त्वं वृषभर्दमर्दवपुषा भार्या त्वमार्यापते गोणित्वं सखिता मृदङ्गवहता चेत्यादिरूपं तदो त्वत्पादे नयनार्पणञ्च कृतवं तद्देहभागो हरिः पूज्या पूज्यतरसैनयेव चेत् को वा तदन्योऽधिकः जननमृतियुतानां सेवया देवतानां न भवति सुकलेशः संशयो नास्ति तत्र अजनिममृतरूपं साम्बमीशं भजन्ते यैः परमसौख्यं तेहि धन्या लभन्ते शिव तव परिचर्या सन्निधानाय गौर्या भव मम गुणदुर्यां बुद्धिकन्यां प्रदासे सकलभुवनबन्धो सच्चिदानन्दसिन्धो सदय हृदयगेहे सर्वदा संवसत्वं जलधिमतनदक्षो नैव पातालभेदी न च वनमृगयायां नैव लुब्धः प्रवीणः असनकुसुमभूषां वस्त्रमुख्यां सपर्यां कथय कथमहं ते कल्पयानीन्दुमौले पूजाद्रव्यसमृद्धयो विरचिताः पूजां कथं कुर्महे पक्षित्वं न च वाकिटत्वमपि न प्राप्तं मया दुर्लभं जाने मस्तकमङ्घ्रिपल्लवमुमा जाने न तेऽहं विभो नग्नाहं हि हितामहेन हरिणा तत्त्वेन तद्रूपिणा असनं गरलं पणीकलापो वसनं चर्म च वाहनं महोक्षः मम दास्यसि किं किमस्ति शम्भो तव पादाम्बुजभक्तिमेव देहि यथा कृथाम्बो निधिसेतुबन्धनः करस्थलादकृतपर्वताधिपः भवानी ते लङ्घितपद्मसम्भव सदाशिवार्चास्तव भावनाक्षमः नतिभिनुतिभिस्त्वमीशा पूजाविधिभिः ध्यानसमाधिभिर्न तुष्टः धनुषा मुशलेन चाश्मभिर्वा वदते प्रीतिकरं तथा करोमि वचसा चरितं वदामि शम्भो अहमुद्योगविदासुते प्रसक्तः मनसा कृतिमीश्वरस्य सेवे शिरसा चैव सदाशिवं नमामि आद्या विद्या हृद्गता निर्गतासि विद्या हृद्या हृद्गता त्वत्प्रसादा सेवे नित्यं श्रीकरं त्वत्पदाब्जं भावेर्मुक्तेर्भजनं राजमौले दूरीकृतानि दुरितानि दुरक्षराणि दौर्भाग्यदुःखदुरहङ्कृति दुर्वचांसि
सारं त्वदीयचरितं नितरां पिबन्तं गौरीशमामिह समुद्दर सत्कटाक्षैं सोमकलाधरमौलो कोमलगनकन्दरे महामहसीं स्वामिनी गिरिजानाते मामकहृदयं निरन्तरं रमतां सारसनाते नयने तावेव करौ सैव कृतकृत्यः ययेयौ यो वर्गं वदति क्षेते सदार्चतः स्मरति अतिमृदुलौ मम चरणावति कठिनं ते मनोभवानीशाम् इति विचिकित्स्यां सन्त्यज शिवकथमासीद्गिरो तथा वेषः धैर्याङ्कुशेन निभृतं रभसादाकृष्य भक्तिशृङ्खलया पुरहरचरणालाने हृदयमदेवं वदानचिद्यन्तैः प्रचरत्यभितः प्रगल्भवृद्ध्या मदवानेश मनःकरी गरीयान् परिगृह्य नयेन भक्तिरज्वा परमस्थाणुपदं दृढं नयामुं सर्वालङ्कारयुक्तां सरलपदयुतां साधुवृत्तां सुवर्णां सद्भिः संस्तूयमानां सरसगुणयुतां लक्षितां लक्षणाढ्याम् उद्यद्भूषा विशेषा उपगतविनयां ज्योत्यमानार्थरेखां कल्याणी देवगौरीप्रिया मम कविता कन्यका त्वं गृहाणा इदं ते युक्तं वा परमशिवकारुण्यजलदे गतोत्तीर्यग्रूपं तव पदशिरोदर्शनदिया हरिब्रह्माणो तौ दिवि भुवि चरन्तो शमयुतौ कथं शम्भो स्वामिन् कथय मम वेद्योऽस्मि पुरतः स्तोत्रेणालमहं प्रवच्मि न मृषा देवा विरिञ्चादया स्तुत्यानां गणनां प्रसङ्गसमये त्वामग्रगण्यं विदुः महात्म्याग्रविचारणप्रकरणे ज्ञानतुषस्तोमव दूतस्त्वां विदुरोत्तमोत्तमफलं शम्भो भवसेवकः।